ॐ शिवस्य अक्षरस्तोत्रं श्रीगणेशाय नमः ॐकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ॐकाराय नमो नमः नमन्ति ऋषयो देवा नमन्त्यप्सरासां गणः नरा नमन्ति देवेशं नकाराय नमो नमः महादेवं महात्मानं महाध्यानं परायणं महापापहरं देवं मकाराय नमो नमः शिवं शान्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं सीकाराय नमो नमः वाहनं वृषभो यस्यः वासुकिः कण्ठभूषणं वामे शक्तिधरं देवं वकाराय नमो नमः यत्र यत्र स्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां यकाराय नमो नमः षडक्षरमिदं स्तोत्रं यः पठे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते ॐ श्री शिवषडक्षरयस्तोत्रं शमपूर्णम् ॐ नमः शिवाय।